पितृपक्ष गुरुवारमध्ये श्रवणकरता स्तुती आदिदेव जया जय जय सर्गादिकारक जया स्पष्ट प्रकाशाण्ड बृहन्मूर्ते जयाक्षर जय सर्वगताचिन्त्य जय जन्म जरापः जय व्यापिन् जया भेद सर्वभूतेष्वस्थित जय नाथ हव्यकव्याशनाव्यय जय विज्ञातसिद्धान्त मायामोहककेशव लोकस्थित्यर्थमनग वराह जय भूदर नृसिंह जय देवारि वक्षस्थलविदारण देवानांतानामातिनाश नवामन जय क्रान्तसमस्तोी नभस्वर्लोकभावन जितं जगदामीश जितं सर्वदा जिदन्ते सर्वभूतेश योगिधेया नमस्तुते नमस्त्वपदेशाय नमः सूक्ष्मस्वरूपिणे नमस्त्रिमूर्तये तुभ्यं विश्वमूर्तये नमस्तु ते ब्रह्मात्श्चिन्त्यते रूपं यत्तत्सतसत् परं विशेषाय तस्मै तुभ्यं नमो नमः पुरुषाख्यं ततो रूपं निर्गुणं गुणवक्तु च प्रकृते परत सूक्ष्मं तन्नमस्यामि ते हरे अव्यक्तादिविशेषान्तमतिसूक्ष्मतमं महत् प्राकृतं तव तद्रूपम् तस्मै देवनमाम्यहं रूपैर्नानविध्यश्च तद्रूपान्तरगोचरं लीलया व्यवहारस्ते तस्मै देवात्मने नमः प्रसीद विष्णुगोविन्द शङ्खचक्र गदाधर धराधरा विन्दाक्ष वासुदेव महेश्वर